ईशानां जगतोऽस्य वेङ्कटपतेर्विष्णोः परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनी पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। पद्मावती पाहि अलमेल्मङ्गा पद्मनाभप्रिया अलमेल्मङ्गा पद्मोद्भवा पाहि अलमेल्मङ्गा पद्मालया पाहि अलमेल्मङ्गा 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 पाहि हरिप्रिये अलमेल्मङ्गा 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 पाहि मां पाहि अलमेल्मङ्गा सुप्रसन्ना पाहि अलमेल्मङ्गा समुद्रतनया पाहि अलमेल्मङ्गा सुरपूजिता पाहि अलमेल्मङ्गा सरोजहस्ता देवी अलमेल्मङ्गा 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 पाहि हरिप्रिये अलमेल्मङ्गा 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 पाहि मां पाहि अलमेल्मङ्गा सौभाग्यदायिनी अलमेल्मङ्गा सरसिज रमणीयगात्रं सुरेन्द्रनाथं सुरपूजिताङ्घ्रिं श्रीवेङ्कटेशं शरणं प्रपद्ये प्रपद्येदं गिरिं प्रायः श्रीनिवासानुकम्पया इक्षुषारस्रवं देव तन्मूर्त्या शर्करायतं समस्तजननीं वन्दे चैतन्यस्तन्यदायिनीम् श्रेयसीं श्रीनिवासस्य करुणामिवरूपिणीं वन्दे लक्ष्मीपतिं देवं शङ्खचक्रगदाधरं विद्यामूर्तिं हयग्रीवं शब्दार्थज्ञानलब्धये अमृतात्मातमेघावम् अमृताहरणं विभुं वाञ्छरात्रगमाचार्यं वन्दे वैकुण्ठभूपरिं विश्वक्सेनं ददातार्क्षं भरद्वाजकपिञ्जलम् विशिष्टादिमुनीन् वन्दे पाञ्चरात्रप्रवर्तकान् पाञ्चरात्रस्य कृत्नस्य सैषा निष्ठा सनातनी ईशा नारायणी देवी स्थिरा नारायणात्मनाम् अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः अस्मत्परमेष्टिगुरुभ्यो नमः गुरुभ्यश्च तद्गुरुभ्यश्च नमो वाकमधीमहे वृणीमहे च तद्राद्यौ दम्पती जगदाम्पती అందరూ ఒకసారి మీ తల్లిదండ్రులకు గురువులకు కులదైవానికి అలమేల్మంగా సమేతుడైనటువంటి వెంకటేశ్వర స్వామి వారికి నమస్కారం చేసుకోండి. అలమేల్మంగ వరద గోవింద గో. ప్రాణాయామం చేసి సంకల్ప ముద్రలో కూర్చోండి. ప్రాణాయామ విధానం తెలించాలి. ప్రాణాయామం మన్నుంగో సంకల్ప ముద్రలో అవకారంగో. आप प्राणायाम जानते हैं तो प्राणायाम कीजिए और संकल्प मुद्रा में बैठिए. తెలియని వాళ్ళు చేతులు జోడించి అమ్మవారిని ప్రార్థన చేసుకోండి. కై కూపిటి ఉకారంగా తాయార ప్రార్థన మనకు. हाथ जोड़कर बैठिए,
माताजी को प्रार्थना कीजिए। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य विरतवक्त्राद्याः पारिषद्या परश्शतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। गोविन्द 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 अद्य श्रीभगवतो महापुरुषस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः विधिअपरार्थे श्री श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतमे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे शकाब्दे मेरोर्दक्षिणदिग्भागे कृष्णा कावेर्योर्मध्यदेशे आदिवराहक्षेत्रे सुवर्णमुखरी नदी सुवर्णमुखरी उत्तरदिग्भागे पद्मसरोवरी तीर्थसमीपे शुकपुरी अग्रहारे अस्मिन् वर्तमाने व्यावहारिकचान्द्रमाणेन प्रभवादि षष्ठिश्रीविजयाभ्युदय नाम संवत्सराणामध्ये मंगलकर विश्वावसु नाम संवत्सरे दक्षिणायने शिशिरऋतौ फाल्गुनमासे कृष्णपक्षे पंचम्यां शुभतिथौ भानुवासरयुक्तायां स्वाती नक्षत्रयुक्तायां श्री विष्णुयोग श्री विष्णुकरण शुभयोग शुभकरण एवं गुणविशेषण विशिष्टायाम् अस्यां शुभतिथौ अस्य देवदेवस्य भगवतो वासुदेवस्य श्रियपदे पुरुषोत्तमस्य अगणितानेक कल्याण गुणगणैकदानस्य अपारकारुण्य सौशील्य सौहार्द सौंदर्य वात्सल्य ऐश्वर्य महोदये जगद्रक्षणार्थम् अवतीर्णस्य श्री अलर्मेल मंगा समेत श्रीनिवास स्वामिनः प्रीत्यर्थं जगत्कारणभूतायाः श्री पद्मावती नायक्याः प्रीत्यर्थं राजराष्ट्राभिवृद्ध्यर्थं लोकक्षेमाभिवृद्ध्यर्थं विशेषतः అందరూ మీ గోత్రము మీ పెద్దల పేర్లు మీ భార్యా పిల్లల పేర్లన్నీ కూడా ஸ்மரண చేసుకోండి సంకల్పం చేసుకోండి எல்லாரும் உங்க பேரு கோத்திரம் பெரியவா பேர் எல்லாமே ஒருவாடு சங்கல்பம் பண்ணிக்கோங்க ಎಲ್ಲರೂ ನಿಮ್ಮ ಹೆಸರು ಗೋತ್ರ ಸಂಕಲ್ಪ ಮಾಡ್ಕೊಳ್ಳಿ आपका गोत्र नाम स्मरण कीजिए संकल्प कीजिए చెప్పండి అందరూ मम सह कुटुंबस्य क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्म अर्थ काम मोक्ष चतुर्विध फल पुरुष अर्थ सिद्ध्यर्थं धन कनक वस्तु वाहनान् अभिवृद्ध्यर्थं राजद्वारे सर्व कार्यान् अनुकूल सिद्ध्यर्थं मम गृहे महालक्ष्मी स्थिर निवास अर्थं श्री अलर्मेल मंगा समेत श्रीनिवास कल्याण महोत्सवं आचार्य अनेन सहायेन कारयिष्ये ఒకసారి అందరూ అమ్మవారికి నమస్కారం చేసుకోండి అలమేలు మంగవరద గోవింద గో నమో కమలకన్యకాయై నమో నమః. శుభోదయం. శుభాన్ని అందించేటువంటి చక్కని శ్రీ విశ్వావసునామ సంవత్సరం ఉత్తరాయణం శిశిర ఋతువు ఫాల్గుణ మాసం కృష్ణపక్షంలో చక్కగా పంచమీ తిథిపూర్వకంగా సాగుతూ ఉండేటువంటి స్వాతి నక్షత్రయుక్తమైనటువంటి శ్రేష్టమైనటువంటి అద్భుతమైనటువంటి నక్షత్రయుక్తమైనటువంటి శుభవారం నాడు అదిగో మాతృమూర్తి తిరుచుకనూరు
దివ్యకాంతగా సుప్రసిద్ధమైనటువంటి పద్మావతి మాతృమూర్తి తమ నిత్య తిరుకల్యాణోత్సవ విశేషాన్ని నిర్వహించుకుంటూ అద్భుతమైన రీతితో సమస్తమైనటువంటి ప్రాణులకు కూడా సుఖాన్ని కలిగిస్తూ చెదరని చక్కని చిరునవ్వులతో అమ్మవారు ఆనందాబ్ధిని అందిస్తున్నటువంటిదై అదిగో స్వామివారు సప్తగిరి సుందర సార్వభౌముడు ఆశీర్వదిస్తుండగా భక్త సంకల్పపూర్వకంగా పాంచరాత్ర ఆగమ విధానాన్ని అనుసరించి తమ నిత్య తిరుకల్యాణోత్సవ విశేషాన్ని నిర్వహించుకుంటున్నటువంటి శుభక్షణాలు. పద్మాసనే పద్మకరే సర్వలోకైకపూజితే సాన్నిధ్యం కురు మే చిత్తే విష్ణువక్షస్థలస్థితే భగవద్దక్షిణే పార్శ్వే శ్రియం దేవీం సహస్థితాం ఈశ్వరీం సర్వభూతానాం జననీం సర్వదేహినాం. అమ్మా, అందమైనటువంటి వికసించినటువంటి దళాలతో కూడినటువంటి శ్రేష్టమైన పద్మంలో అవతరించి పద్మాసనగా అందమైనటువంటి హస్త పద్మాలలో పద్మద్వయాన్ని చక్కగా ధరించిన దానివై విష్ణువక్షస్థల స్థితిగా గొప్పదైనటువంటి ఆనందాన్ని అందించేటువంటి దివ్యమూర్తి రూపిణి అమ్మ. భగవంతుని యొక్క దక్షిణ పార్శ్వంలో అదిగో శ్రేష్టమైనటువంటి స్వర్ణ సింహాసనం మీద స్వామివారితో చక్కగా కలిసి కూర్చున్నటువంటిదై సమస్త ప్రాణులకు జననిగా సమస్త ప్రాణులకు సుఖాన్ని అందించేటువంటిదిగా చెదరని చిరునవ్వులతో ఎవరైతే అద్భుతమైనటువంటి ముఖపద్మంతో ఆశీర్వదిస్తున్నారో అటువంటి మాతృమూర్తి శ్రేష్టమైనటువంటి పాంచరాత్ర ఆగమ విధానంలో విష్ణు పద్మ కపింజలాది మహర్షుల చేత చక్కగా వ్యాప్తి చేయబడినటువంటి ఆగమ విశేషంలో తమ యొక్క మంత్రక్షేత్రమైనటువంటి తిరుచుకనూరు క్షేత్రంలో మంగాంబ అలమేలు మంగాంబ అదిగో స్వీకరిస్తున్నారు తమ నిత్య తిరుకల్యాణ విశేషాన్ని. అద్భుతమైనటువంటి మాంగళ్య విశేషాలతో కూడిన మంగళధ్వనుల మధ్య అమ్మవారు అదిగో ఆచార్యులు కైంకర్యపరులు ఆగమ విధానపూర్వకంగా ముద్రాపూర్వకంగా జయాసూత్రవతి సమేతంగా విశ్వక్సేన ఆరాధనతో చక్కగా తమ నిత్య తిరుకల్యాణాన్ని ఆరంభిస్తున్నటువంటి శుభక్షణాలు. చారుస్మితాం చారుదంతీం చారునేత్రాననభ్రువం సుకపోలాం సుకర్ణాగ్రన్యస్తమౌక్తికకుండలం. చక్కని అద్భుతమైన అందమైన చిరునవ్వులతో మల్లెమొగ్గల్లాంటి చక్కగా కూర్చినటువంటి శ్రేష్టమైనటువంటి పలువరుసతో అందమైనటువంటి ముఖపద్మంలో కాంతులీనుతున్నటువంటి ఆ శ్రేష్టమైనటువంటి కనుబొమలతో ఎవరైతే అందమైనటువంటి తమ యొక్క నాసికాగ్రంలో ఉంచబడినటువంటి మెరుస్తున్నటువంటి ముఖ్యలతో ఎవరైతే మౌక్తిక కుండలాలను ధరించి ఆశీర్వదిస్తున్నారో అటువంటి తల్లి అదిగో స్వర్ణ సింహాసనస్థయై స్వీకరిస్తూ ఉన్నారు కళ్యాణాన్ని. బ్రహ్మతేన పునీమహే ఉభాభ్యాం దేవ సవితః పవిత్రేణ సవేన చ ఇదం బ్రహ్మ పునీమహే వైశ్వదేవీ పునతి దేవ్యాగాత్ యస్యై బహ్వీస్తనువో వీతపృష్ఠాః తయా మదంతః సధమాద్యేషు వయగ్స్యామపతయోరయీణాం వైశ్వానరో రశ్మిభిర్మా పునాతు వాతః ప్రాణేనే శిరోమయో భూః ద్యావా పృథివీ పయసా పయోభిః ఋతావరీ యజ్ఞియేమా పునీతాం బృహద్భిः సవితస్త్రిభిः పరిశిష్టైర్దేవమన్మభిः అగ్నే దక్షైః పునాహిమా येन देवा अपुनत येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संभृतगं रसं सर्पगं सपूतमश्नाति स्वदितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः संभृतगं रसं तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मधूदकं पावमानी स्वस्त्ययनीः सुदुघा हि पयस्वतीः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतगं हितं
पावमानीर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवैर्देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघा हि घृतश्च्युतः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रः सुनीति सहमा पुनातु सोमस्वस्त्या वरुणः समीक्ष्य यमो राजा प्रमृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ श्येनाय पत्वने स्वाहा आवट स्वयमभिगूर्तायेति स्वयम् अभिगूर्ताय नमः विष्टम्भायेति विस्तम्भाय धर्मणे स्वाहा आवट स्वयमभिगूर्तायेति स्वयम् अभिगूर्ताय नमः परिधय इति परिधये जनप्रथनायेति जनप्रथनाय स्वाहा आवट स्वयमभिगूर्तायेति स्वयम् अभिगूर्ताय नमः ऊर्जे होत्राणां स्वाहा आवट स्वयमभिगूर्तायेति स्वयम् अभिगूर्ताय नमः पयसे होत्राणां स्वाहा आवट स्वयमभिगूर्तायेति स्वयम् अभिगूर्ताय नमः प्रजापतय इति प्रजापतये मनवे स्वाहा आवट स्वयमभिगूर्तायेति स्वयम् अभिगूर्ताय नमः ऋतं ऋतपा इत्यृतापाः सुवर्पाडिति सुवः पाट स्वाहा आपट स्वयमभिगूर्तायेति स्वयम् अभिगूर्ताय नमः तृम्पन्तां होत्रा आह मधो ओह घृतस्य यज्ञपतिमिति यज्ञपतिं ऋषयः येन सा आहुः प्रजा इति प्राजाः निर्भक्ता इति निः भक्ताः अनुतप्यमाना इत्यनुतप्यमानाः मधव्यौ स्तोकौ अपेतितौ रराधासमिति नः ताभ्यां सृजतो विश्वकर्मेति विश्वकर्मा घोराः ऋषयः नमः अस्तु एभ्यः चक्षुषः येषां मनसः च सन्धाविति सन्धौ बृहस्पतये महीसत् द्युमदिति द्युमत् नमः नमः विश्वकर्मण इति विश्वकर्मणे सह उपातु अस्मान् अनन्यान् सोमपानिति सोमपान् मन्यमानः प्राणस्येति प्राणस्य विद्वान् समर इति सम् अरेण धीरः एनः चक्रवान् महीबद्धः एषां तं विश्वकर्मन्निति विश्वकर्मन् प्रेति मुञ्च स्वस्तये ये भक्षयन्तः न वसूनि आनृहुः यान् अग्नयः अन्वतप्यन्तेत्यनो अतप्यन्ताधिष्णियाः इयं तेषाम् अवया दुरिष्ट्या इति दुः इष्ट्यै स्विष्टिमिति सु इष्टिं नहातां कृणोतु विश्वकर्मेति विश्वकर्मा नमः पितृभ्य इति पितृभ्यः अभीति ये नः अख्यन् यज्ञकृत इति यज्ञकृतः यज्ञकामा इति यज्ञकामाः सुदेवा इति सुदेवाः अकामाः वह दक्षिणां न नीनिमा मा नः तस्मात् येन सह पापयिष्टा यावन्तः वै सदस्याः ते सर्वे दक्षिण्याः तेभ्यः यः दक्षिणां न नये एत एति एभ्यः वृश्चेत यत्
वैश्वकर्मणानीति वैश्वकर्मणानि जुहोति सदस्यान् एव तत् प्रीणाति अस्मे इति देवासः वपुषे चिकित्सतायम् आशिरा दम्पती इति वामम् अश्नुतः पुमान् पुत्रः जायते विन्दते वसु अथ विश्वे अरपाः एधते गृहः आशीर्दायेत्याशीः दाया दम्पती इति वामम् अश्नुताम् अरिष्टः राजः सचताम् समोकसेति सम् ओकसा आयः एति असिचत् सन्दुग्धमिति सम् दुग्धम् कुम्भ्या सह इष्टेन यामन् अमतिं जहातो सह सर्पिर्ग्रीवीति सर्पिः ग्रीवी पीवरी अस्या जाया पीवानः पुत्राः अकृशासः अस्या सहजानिरिति सहजानिः यः सुमघस्यमान इति सुमघस्यमानः इंद्राय आशिरं सह कुम्भ्या अदात् आशीरित्या आशीः मे ऊर्जम् उता सुप्रजास्त्वमिति सुप्रजाः त्वम् इशं दधातो द्रविणं सवर्चसमिति सा वर्चसं संजयन्निति संजयन् क्षेत्राणि सहसा अहम् इन्द्राकृण्वानः अन्यान् अधरान् सपत्नान् भूतम् असि भूते मा आधाः मुखम् असि मुखम् भूयासम् द्यावा पृथिवीभ्यामिति द्यावा पृथिवीभ्यां त्वा परीति गृह्णामि विश्वे त्वा देवाः वैश्वानराः प्रेतीच्यावयन्तु दिवि देवान् दृगंह अन्तरिक्षे वयागंसि पृथिव्याम् पार्थिवान् ध्रुवं ध्रुवेण हविषा अवेति सोमं नयामसि यथा नः सर्वम् इत जगत् अयक्ष्मं सुमना इति सुमना आह असत् यथा नः इन्द्रः इत विशः कैवलीः सर्वा आह समनस इति सा मनसः करत् यथा नः सर्वा आह इत दिशः अस्माकं कैवलीः असन् यत् वै होता अध्वर्युम् अभ्याह्वयत इत्यभि आह्वयते वज्रम् एनम् अभिप्रेति वर्तयति उक्थशा इत्युक्थशाः इति आह प्रातः सवनमिति प्रातः सवनं प्रतिगीर्येति प्रतिगीर्या त्रीणि एतानि अक्षराणि त्रिपदेति त्रिपदा गायत्री गायत्रं प्रातः सवनमिति प्रातः सवनं गायत्र्या एव प्रातः सवन इति प्रातः सवने वज्रम् अन्तः धत्ते उक्थं वाचि इति आह माध्यन्दिनं सवनं प्रतिगीर्येति प्रतिगीर्या चत्वारि एतानि अक्षराणि चतुष्पदेति चतुः पदा त्रिष्टुप त्रैष्टुभं माध्यन्दिनं सवनं त्रिष्टुभ एव माध्यन्दिने सवने वज्रम् अन्तः धत्ते उक्थं वाचि इन्द्राय इति आह तृतीय सवनमिति तृतीय सवनम् प्रतिगीर्येति प्रतिगीर्या सप्त एतानि अक्षराणि सप्तपदेति सप्तपदा शक्वरी शाक्वरः वज्रः वज्रेण एव तृतीय सवन इति तृतीय सवने वज्रम् अन्तः धत्ते ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति सः तु वै अध्वर्युः स्यात् यः यथा सवनमिति यथा सवनं प्रतिगर इति प्रतिगरे छन्दागुंसि सम्पादयेदिति सम्पादयेत् तेजः प्रातः सवन इति प्रातः सवने आत्मन् दधीता इन्द्रियं माध्यन्दिने सवने पशून् तृतीय सवन इति तृतीय सवने इति उक्थशा इत्युक्थशाः इति आह प्रातः सवनमिति प्रातः सवनं प्रतिगीर्येति प्रतिगीर्य त्रीणि एतानि अक्षराणि त्रिपदेति त्रिपदा गायत्री गायत्रं प्रातः सवनमिति प्रातः सवनं प्रातः सवन इति प्रातः सवने एव
प्रतिगर इति प्रतिगरे छन्दागुंसि समिति पादयति अथो इति तेजः वै गायत्री तेजः प्रातः सवनमिति प्रातः सवनं तेजः एव प्रातः सवन इति प्रातः सवने आत्मन् धत्ते उक्थं वाचि इति आह माध्यन्दिनं सवनं प्रतिगीर्येति प्रतिगीर्य चत्वारि एतानि अक्षराणि चतुष्पदेति चतुः पदा त्रिष्टुप् त्रैष्टुभं माध्यन्दिनं सवनं माध्यन्दिने एव सवने प्रतिगर इति प्रतिगरे छन्दागुंसि समिति पादयति अथो इति इन्द्रियं वै त्रिष्टुक् इन्द्रियं माध्यन्दिनं सवनम् इन्द्रियम् एव माध्यन्दिने सवने आत्मन् धत्ते उक्थं वाचि इन्द्राय इति आह तृतीय सवनमिति तृतीय सवनम् एव प्रतिगीर्येति प्रतिगीर्य सप्त एतानि अक्षराणि उक्थं वाचि इन्द्राय इति आह तृतीय सवनमिति तृतीय सवनं प्रतिगीर्येति प्रतिगीर्य सप्त एतानि अक्षराणि सप्तपदेति सप्तपद शक्वरी शाक्वराः पशवः जागतम् तृतीय सवनमिति तृतीय सवनं तृतीय सवन इति तृतीय सवने एव प्रतिगर इति प्रतिगरे छन्दागुंसि समिति पादयति अथो इति पशवः वै जगति पशवः तृतीय सवनमिति तृतीय सवनं पशून् एव तृतीय सवन इति तृतीय सवने आत्मन् धत्ते यत् वै होता अध्वर्युम् अभ्याह्वयत इत्यभि आह्वयते आव्यम् अस्मिन् दधाति तत् यत् न अपहनीतेत्यपहनीता पुरा अस्य संवत्सरादिति संवत्सरात् गृहे एति वेवीरन् शोगुंसा मोदः इव इति प्रत्याह्वयत इति प्रति आह्वयते तेन एव तत् अपेति हते यथा वै आयतामित्यायता प्रतीक्षत इति प्रतीक्षते एवम् अध्वर्युः प्रतिगरमिति प्रतिगरं प्रतीति ईक्षते यत् अभिप्रतिगृणीयादित्यभिप्रतिगृणीयात् यथा आयतयेत्यायतया समृच्छत इति समृच्छते एतादृक् एव तत् यत् अर्धर्चादित्यर्धर्चात् लुप्येत यथा धावद्भ्य इति धावद्भ्यः हीयते तादृक् एव तत् प्रबाहुगिति प्रबाहुक वै ऋत्विजाम् उद्गीथा इत्युत गीथाः उद्गीथ इत्युत गीथः एव उद्गातॄणामित्युत गातॄणाम् ऋचः प्रणव इति प्रणवः उक्थशगुंसिनामित्युक्थशगुंसिनाम् प्रतिगर इति प्रतिगरः अध्वर्यूणां यः एवं विद्वान् प्रतिगृणातीति प्रतिगृणाति अन्नाद इत्यन्नादः एव भवति एति अस्य प्रजायामिति प्रजायां वाजी जायते इयं वै होता असौ अध्वर्युः यत् आसीनः शगुंसति अस्याः एव तत् होता न एति आस्ते इव हि इयम् अथो इति इमाम् एव तेन यजमानः दुहे यत् तिष्ठन् प्रतिगृणातीति प्रतिगृणाति अमुष्याः एव तत् अध्वर्युः न एति तिष्ठति इव हि असौ अथो इति अमुम् एव तेन यजमानः दुहे यत् आसीनः शगुंसति तस्मात् इतः प्रदानमितीतः प्रदानम् देवाः उपेति जीवन्ति यत् तिष्ठन् प्रतिगृणातीति प्रतिगृणाति तस्मात् अमुतः प्रदानमित्यमुतः प्रदानम् मनुष्याः उपेति जीवन्ति यत् प्राङ् आसीनः शगुंसति प्रत्यङ् तिष्ठन् प्रतिगृणातीति प्रतिगृणाति तस्मात् प्राचीनं रेतः धीयते
प्रतीचीः प्रजा इति प्राजाः जायन्ते यत् वै होता अध्वर्यम् अभ्याह्वयत इत्यभि आह्वयते वज्रम् एनम् अभिप्रेति वर्तयति पराङ् एति वर्तते वज्रम् एवातत् नीति करोति उपयाम गृहीत इत्युपयाम गृहीतः असि वाक्षसदिति वाक्षसत् असि वाक्पाभ्यामिति वाक्पाभ्याम् त्वा कर्तुपाभ्यामिति क्रतुपाभ्याम् अस्या यज्ञस्य ध्रुवस्य अध्यक्षाभ्यामित्यधि अक्षाभ्याम् गृह्णामि उपयाम गृहीत इत्युपयाम गृहीतः असि ऋतसदित्यर्तसत् असि चक्षुष्पाभ्यामिति चक्षुःपाभ्याम् त्वा कर्तुपाभ्यामिति क्रतुपाभ्याम् अस्या यज्ञस्य ध्रुवस्य अध्यक्षाभ्यामित्यधि अक्षाभ्याम् गृह्णामि उपयाम गृहीत इत्युपयाम गृहीतः असि श्रुतसदिति श्रुतसत् असि श्रोत्रपाभ्यामिति श्रोत्रपाभ्याम् त्वा कर्तुपाभ्यामिति क्रतुपाभ्याम् अस्या यज्ञस्य ध्रुवस्य अध्यक्षाभ्यामित्यधि अक्षाभ्याम् गृह्णामि देवेभ्यः त्वा विश्वदेवेभ्य इति विश्वदेवेभ्यः त्वा विश्वेभ्यः त्वा देवेभ्यः विष्णो उरुक्रमेत्युरुक्रम एषः ते सोमः तं रक्षस्व तं ते दुश्चक्ष इति दुः चक्ष आह मा अवेतिख्यत् मयि वसुः पुरो वसुरिति पुरः वसुः वाक्पा इति वाक्पाः वाचं मे पाहि मयि वसुः विदद्वसुरिति विदत् वसुः चक्षुष्पा इति चक्षुः पाः चक्षुः मे पाहि मयि वसुः संयद्वसुरिति संयत् वसुः श्रोत्रपा इति श्रोत्रपाः श्रोत्रं मे पाहि भूः असि श्रेष्ठः रश्मीनां प्राणपा इति प्राणपाः प्राणमिति प्राणं मे पाहि धूः असि श्रेष्ठः रश्मीनाम् अपानपा इत्यपानपाः अपानमित्यपानं मे पाहि यः नः इन्द्रवायु इति इन्द्रवायुः मित्रावरुणाविति मित्रावरुणौ अश्विनौ अभिदासतीत्यभिदासते भ्रातृव्यः उत्पिपीत इत्युत्पिपीते शुभः पति इति इदम् अहं तम् अधरं पादयामि यथा इन्द्र अहम् उत्तम इत्युत्तमः चेतयानि प्रेति सह अग्ने तव ऊतिभिरित्यूतिभिः सुवीराभिरिति सुवीराभिः तरति वाजकर्मभिरिति वाजकर्माभिः यस्या त्वं सख्यम् आविथा प्रेति होत्रे पूर्व्यं वचः अग्नये भरत बृहत् विपामिति विपां ज्योतिगुंषि बिभ्रते न वेधसे अग्ने त्रीते वाजिना त्रिसधस्थेति सधास्था तिस्रः ते जिह्वाः ऋतजातेत्यर्ता जाता पूर्वीः तिस्रः उ ते तनुवः देववाता इति देववाताः ताभिः नः पाहि गिरः अप्रयुच्छन्नित्यप्रयुच्छन् समिति वां कर्मणा समिति ईशा हिनोमि इन्द्रा विष्णु इति इन्द्रा विष्णु अपसः पारे अस्य जुषेथा यज्ञं द्रविणं च धत्तम् अरिष्टैः नः पथिभिरिति पथिभिः पारयन्ता उभा जिज्ञथुः नापरेति जयेथे इति नापरेति जिज्ञे कतरः च न एनोः इन्द्रः च विष्णो इति यत् अपस्पृधेथां त्रेधा सहस्रं पीति तत् ऐरयेथा त्रीणि आयुगुंषि तव जातवेद इति जातवेदः तिस्रः आजानीरित्या आजानीः उषसः ते अग्ने एताभिः देवानाम् अवः यक्षि विद्वान् अथ भव यजमानाय शं योः अग्निः त्रीणि त्रिधातूनि तित्रिधातूनि एति क्षेति विदथा कविः सः त्रीन् एकादशान् इह यक्षत् च पिप्रयत् च नः विप्रः दूतः परिष्कृतः नभन्ताम्
अन्यके समे इंद्रा विष्णु इतीन्द्रा विष्णु दृगंहिताः शंबरस्य नवापुरः नवतिं चास्त्यधिष्टं शतं वर्चिनः सहस्रं च साकं हथः अप्रति असुरस्य वीरान् उत माता महिषम् अन्विति अवेनत् अमि इति त्वा जहति पुत्र देवाः अथ अब्रवीत् वृत्रम् इन्द्रः हनिष्यन् सखे विष्णो इति वितरमिति वीतरं वीति क्रमस्व अग्ने तेजस्विन् तेजस्वी त्वं देवेषु भूयाः तेजस्वन्तं माम् आयुष्मन्तं वर्चस्वन्तं मनुष्येषु कुरु दीक्षायै च त्वा तपसः च तेजसे जुहोमि तेजो विदिति तेजः वित् असि तेजः मा हासीत् मा अहं तेजः हासिषं मां तेजः हासीत् इन्द्र ओजस्विन् ओजस्वी त्वं देवेषु भूयाः ओजस्वन्तं माम् आयुष्मन्तं वर्चस्वन्तं मनुष्येषु कुरु ब्रह्मणः च त्वा क्षत्रस्य च ओजसे जुहोमि ओजो विदित्योजः वित् असि ओजः मा हासीत् मा अहम् ओजः हासिषं माम् ओजः हासीत् सूर्यभ्राजस्विन् भ्राजस्वी त्वं देवेषु भूयाः भ्राजस्वन्तं माम् आयुष्मन्तं वर्चस्वन्तं मनुष्येषु कुरु वायोः च त्वा अपां च भ्राजसे जुहोमि सुवर्पिदिति सुवहावित् असि सुवः मा हासीत् मा अहं सुवः हासिषं मां सुवः हासीत् मयि मेधा मयि प्रजामिति प्राजा मयि अग्निः तेजः दधातु मयि मेधा मयि प्रजामिति प्राजा मयि इन्द्रः इन्द्रियं दधातु मयि मेधा मयि प्रजामिति प्राजा मयि सूर्यः भ्राजः दधातु वायुः हिंकर्तेति हिं कर्ता अग्निः प्रस्तोतेति प्रस्तोता प्रजापतिरिति प्रजापतिः सामा बृहस्पतिः उद्गातेत्युद्गाता विश्वे देवाः उपगातार इत्युपगातारः मरुतः प्रतिहर्तार इति प्रतिहर्तारः इन्द्रः निधनमिति निधनं ते देवाः प्राणभृत इति प्राणाभृतः प्राणमिति प्राणं मयि दधतु एतत् मयि सर्वम् अध्वर्युः उपाकुर्वन्नित्युपाकुर्वन् उद्गातृभ्य इत्युद्गातृभ्यः उपाकरोति इत्युपाकरोति ते देवाः प्राणभृत इति प्राणाभृतः प्राणमिति प्राणं मयि दधतु इति आह एतत् एव सर्वम् आत्मन् धत्ते इडा देवहूरिति देवहूः मनुः यज्ञनीरिति यज्ञानीः बृहस्पतिः उक्थामदानीत्युक्थामदानी शगंसिषत् विश्वे देवाः सूक्तवाच इति सूक्तवाचः पृथिवी मातः मा आहिगंसीः मधु मनिष्ये मधु जनिष्ये मधु वक्ष्यामि मधु वदिष्यामि मधुमतीमिति मधुमतीं देवेभ्यः वाचम् उद्यासम् शुश्रूषेण्यां मनुष्येभ्यः तं मा देवाः अवन्तु शोभायै पितरः अन्विति मदन्तु वसवः त्वा प्रेति बृहन्तु गायत्रेण छन्दसा अग्नेः प्रियं पाथः उपेति इहि रुद्राः त्वा प्रेति बृहन्तु त्रैष्टुभेन छन्दसा इन्द्रस्य प्रियं पाथः उपेति इहि आदित्याः त्वा प्रेति बृहन्तु जागतेन छन्दसा विश्वेषां देवानां प्रियं पाथः उपेति इहि मान्दासु ते शुक्रम् एति धूनोमि बन्धनासु कोतनासु नूतनासु रेषीषु मेषीषु वाशीषु विश्वभृत्स्विति विश्वभृत्सु माध्वीषु ककुहासु शक्वरीषु शुक्रासु ते शुक्रम् एति धूनोमि शुक्रं ते शुक्रेण गृह्णामि अह्नः
रूपेण सूर्यस्य रश्मिभिरिति रश्मिभिः एति अस्मिन् उग्राः अचुच्य बहु दिवः धारा आह असश्चत ककुहं रूपं वृषभस्य रोचते बृहत् सोमः सोमस्य पुरोगा इति पुरःगाः शुक्रः शुक्रस्य पुरोगा इति पुरःगाः यत् ते सोमा अदाभ्यं नाम जागृवी तस्मै ते सोमा सोमाय स्वाहा उषिक त्वं देवा सोमा गायत्रेण छन्दसा अग्नेः प्रियं पाथः अपीति इहि वशी त्वं देवा सोमा त्रैष्टुभेन छन्दसा इन्द्रस्य प्रियं पाथः अपीति इहि अस्मत्सखेत्यस्मत् सखा त्वं देवा सोमा जागतेन छन्दसा विश्वेषां देवानां प्रियं पाथः अपीति इहि एति नः प्राण इति प्राणः एतो परावत इति परावतः एति अन्तरिक्षात् दिवः परि आयुः पृथिव्याः अधीति अमृतम् असि प्राणायेति प्राणाय त्वा इन्द्राग्नि इति इन्द्र अग्नि मे वर्चः कृणुताम् वर्चः सोमः बृहस्पतिः वर्चः मे विश्वे देवाः वर्चः मे धत्तम् अश्विना दधन्वे वा आयत् इम् अन्विति वोचत् ब्रह्माणि वेः उ तत् परीति विश्वानि काव्यानेमिः चक्रम् इव अभवत् एतत् वै अपां नामधेयमिति नामधेयं गुह्यं यत् आधावा इत्याधावाः मान्दासूते शुक्र शुक्रम् एति धुनोमि इति आह अपाम् एव नामधेयेनेति नामधेयेन गुह्येन दिवः वृष्टिम् अवेति रुन्धे शुक्रं ते शुक्रेण गृह्णामि इति आह एतत् वै अह्नः रूपं यत् रात्रिः सूर्यस्य रश्मयः वृष्ट्या आह ईशते अह्नः एव रूपेण सूर्यस्य रश्मिभिरिति रश्मिभिः दिवः वृष्टिं श्यावयति एति अस्मिन् उग्राः अचुच्य बहु इति आह यथा यजुरिति यथा यजुः एव एतत् ककुहं रूपं वृषभस्य रोचते बृहत् इति आह एतत् वै अस्य ककुहं रूपं यत् वृष्टिः रूपेण एव वृष्टिम् अवेति रुन्धे यत् ते सोमा अदाभ्यं नाम जागृवि इति आह एषः ह वै हविषा हविः यजति यः अदाभ्यं गृहीत्वा सोमाय जुहोति परेति वै एतस्य आयुः प्राण इति प्राणः एति यः अगुंशुं गृह्णाति एति नः प्राण इति प्राणः एतो परावत इति परावतः इति आह आयुः एव प्राणमिति प्राणम् आत्मन् धत्ते अमृतम् असि प्राणायेति प्राणाय त्वा इति हिरण्यम् अभिवीति अनिति अमृतं वै हिरण्यम् आयुः प्राण इति प्राणः अमृतेन एव आयुः आत्मन् धत्ते शतमानमिति शतमानं भवति शतायुरिति शत आयुः पुरुषः शतेन्द्रिय इति शत इन्द्रियः आयुषि एव इन्द्रिये प्रतीति तिष्ठति अपः उपेति स्पृशति भेषजं वै आपः भेषजम् एव कुरुते वायुः वायुः असि प्राण इति प्राणः नाम सवितुः आधिपत्य इत्याधिपत्ये अपानमित्यपानं मे एदाह चक्षुः असि श्रोत्रं नाम धातुः आधिपत्य इत्याधिपत्ये आयुः मे एदाह रूपम् असि वर्णः नाम बृहस्पतेः आधिपत्य इत्याधिपत्ये प्रजामिति प्राजा मे एदाह ऋतम् असि सत्यं नाम इन्द्रस्य आधिपत्य इत्याधिपत्ये क्षत्रं मे एदाह भूतम् असि भव्यं नाम पितॄणाम् आधिपत्य इत्याधिपत्ये अपाम् ओषधीनां
गर्भं धाः ऋतस्य त्वा व्योमन इति व्योमने ऋतस्य त्वा विभूमन इति विभूमने ऋतस्य त्वा विधर्मन इति विधर्मने ऋतस्य त्वा सत्याय ऋतस्य त्वा ज्योतिषे प्रजापतिरिति प्रजापतिः विराजमिति विराजम् अपश्यत् तया भूतं च भव्यं च असृजत तां ऋषिभ्य इत्यऋषिभ्यः तिरः अदधात् तां जमदग्निः तपसा अपश्यत् तया वै सः प्रश्नीन् कामान् असृजत तत् प्रश्नीनां प्रश्नित्वमिति प्रश्नीत्वं यत् प्रश्नयः गृह्यन्ते प्रश्नीन् एव तैः कामान् यजमानः अवेति रुन्धे वायुः असि प्राण इति प्राणः नाम इति आह प्राणापानाविति प्राणा अपानौ एव आत्मन् धत्ते चक्षुः असि श्रोत्रं नाम इति आह आयुः एव अवेति रुन्धे रूपम् असि वर्णः नाम इति आह प्रजामिति प्रजाम् एव अवेति रुन्धे ऋतम् असि सत्यं नाम इति आह क्षत्रम् एव अवेति रुन्धे भूतम् असि भव्यं नाम इति आह पशवः वै अपाम् ओषधीनां गर्भः पशून् एव अवेति रुन्धे एतावत् वै पुरुषं परितः तत् एव अवेति रुन्धे ऋतस्य त्वा व्योमन इति व्योमने इति आह इयं वै ऋतस्य व्योमेति व्योमा इमाम् एव अभीति जयति ऋतस्य त्वा विभूमन इति विभूमने इति आह अन्तरिक्षं वै ऋतस्य विभूमेति विभूमा अन्तरिक्षम् एव अभीति जयति ऋतस्य त्वा विधर्मन इति विधर्मने इति आह द्यौः वै ऋतस्य विधर्मेति विधर्मा दिवम् एव अभीति जयति ऋतस्य त्वा सत्याय इति आह दिशः वै ऋतस्य सत्यं दिशः एव अभीति जयति ऋतस्य त्वा ज्योतिषे इति आह सुवर्ग इति सुभागः वै लोकः ऋतस्य ज्योतिः सुवर्गमिति सुभागम् एव लोकम् अभीति जयति एतावन्तः वै देवलोका इति देवलोकाः तान् एव अभीति जयति दशासमिति पद्यन्ते दश अक्षरेति दश अक्षरा विराडिति विराट् अन्नं विराडिति विराट् विराजीति विराजी एव अन्नाद्य इत्यन्ना अद्य प्रतीति तिष्ठति संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लुप्तं क्लुप्तं श्रेयो वसीय आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागुस्तेजस्वानातपग्गस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మి ఇంట నలరు కొమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మి ఇంట నలరు కొమ్మ పోయమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మి ఇంట నలరు కొమ్మ పోయమ్మ
అలమేల్ మంగ నాంచారమ్మ తమ్మి ఇంట నలరు కొమ్మ తమ్మి ఇంట నలరు కొమ్మ నీరిలోన తల్లడించి నీకే తల వంచి నీరి కింద పులకించి నీరమణుండు నీరిలోన తల్లడించి నీకే తల వంచి నీరి కింద పులకించి నీరమణుండు గోరికొన చెమరించి కోపమే పచరించి గోరికొన చెమరించి కోపమే పచరించి సారెకు నీ అలుకయిటే సాలించవమ్మా గోరికొన చెమరించి కోపమే పచరించి సారెకు నీ అలుకయిటే సాలించవమ్మా అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మి ఇంట నలరు కొమ్మ ఓయమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మి ఇంట నలరు కొమ్మ తమ్మి ఇంట నలరు కొమ్మ నీకుగానే చెయ్యి చాచి నిండా కోపము రేచి మేకొని నీ విరగాన మేను వెంచి నీకుగానే చెయ్యి చాచి నిండా కోపము రేచి మేకొని నీ విరగాన మేను వెంచి ఈ కడాకడి సతుల హృదయమే పెరరేచి ఈ కడాకడి సతుల హృదయమే పెరరేచి ఆకు మడిచియనైన ఆనతీయవమ్మ ఈ కడాకడి సతుల హృదయమే పెరరేచి ఆకు మడిచియనైన ఆనతీయవమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మి ఇంట నలరు కొమ్మ ఓయమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మి ఇంట నలరు కొమ్మ తమ్మి ఇంట నలరు కొమ్మ చక్కదనములె పెంచి సకలము గాదలంచి నికపు వెంకటేశుడు నీకే పొంచి నీ చక్కదనములె పెంచి సకలము గాదలంచి నికపు వెంకటేశుడు నీకే పొంచి నీ మక్కువతో అలమేల్ మంగ నాంచారమ్మ మక్కువతో అలమేల్ మంగ నాంచారమ్మ అక్కున నాతని నీటే అలరించవమ్మ మక్కువతో అలమేల్ మంగ నాంచారమ్మ అక్కున నాతని నీటే అలరించవమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మి ఇంట నలరు కొమ్మ ఓయమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మి ఇంట నలరు కొమ్మ తమ్మి ఇంట నలరు కొమ్మ
देवाः वै यत् यज्ञेन न अवारुन्धतेत्यवा अरुन्धत तत् परैः अवेति अरुन्धत तत् पराणां परत्वमिति परात्वं यत् परे गृह्यन्ते यत् एव यज्ञेन न अवरुन्ध इत्यवरुन्धे तस्य अवरुध्य इत्यवरुध्यै इयं प्रथमं गृह्णाति इमम् एव तेन लोकम् अभीति जयति यं द्वितीयम् अन्तरिक्षं तेन यं तृतीयम् अमुम् एव तेन लोकम् अभीति जयति यत् एते गृह्यन्ते एषाम् लोकानाम् अभिजित्य इत्यभिजित्यै उत्तरेष्वित्युत्तरेषु अहस्वित्यहसु अमुतः अर्वाञ्चः गृह्यन्ते अभिजित्येत्यभिजित्य एव इमान् लोकान् पुनः इमं लोकं प्रत्यवरोहन्तीति प्रति अवरोहन्ति यत् पूर्वेषु अहस्वित्यहसु इतः परा अञ्चः गृह्यन्ते तस्मात् इतः परा अञ्चः इमे लोकाः यत् उत्तरेष्वित्युत्तरेषु अहस्वित्यहसु अमुतः अर्वाञ्चः गृह्यन्ते तस्मात् अमुतः अर्वाञ्चः इमे लोकाः तस्मात् अयातयां न इत्ययातायां नः लोकान् मनुष्याः उपेति जीवन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति कस्मात् सत्यात् अभ्य इत्यतभ्यः ओषधयः समिति भवन्ति ओषधयः मनुष्याणाम् अन्नं प्रजापतिमिति प्रजापतिं प्रजा इति प्राजाः अनुप्रेति जायन्ते इति परान् अन्विति इति ब्रूयात् यत् गृह्णाति अद्भ्य इत्यतभ्यः त्वा ओषधीभ्य इत्योषधीभ्यः गृह्णामि इति तस्मात् अद्भ्य इत्यतभ्यः ओषधयः समिति भवन्ति यत् गृह्णाति ओषधीभ्य इत्योषधीभ्यः त्वा प्रजाभ्य इति प्राजाभ्यः गृह्णामि इति तस्मात् ओषधयः मनुष्याणाम् अन्नं यत् गृह्णाति प्रजाभ्य इति प्राजाभ्यः त्वा प्रजापतय इति प्रजापतये गृह्णामि इति तस्मात् प्रजापतिमिति प्रजापतिं प्रजा इति प्राजाः अनुप्रेति जायन्ते प्रजापतिरिति प्रजापतिः देवासुरानिति देवा असुरान् असृजता तत् अन्विति यज्ञः असृज्यता यज्ञं छन्दागुंसीते विश्वञ्चः वीति अक्रामन् सः असुरान् अन्विति यज्ञः अपेति अक्रामत् यज्ञं छन्दागुंसीते देवाः अमन्यन्त अमि इति वै इदम् अभूवन् यत् वयं स्मः इति ते प्रजापतिमिति प्रजापतिम् उपेति अधावन् सः अब्रवीत् प्रजापतिरिति प्रजापतिः छन्दसां वीर्यम् आदायेत्य आदाय तत् वः प्रेति दास्यामि इति सः छन्दसां वीर्यम् आदायेत्य आदाय तत् एभ्यः प्रेति अयच्छत् तत् अन्विति छन्दागुंसि अपेति अक्रामन् छन्दागुंसि यज्ञः ततः देवाः अभवन् परेति असुराः यः एवं छन्दसां वीर्यं वेद एति श्रावय अस्तु श्रौषट् यजाये यजामहे वषट्कार इति वषट्कारः भवति आत्मना परेति अस्य भ्रातृव्यः भवति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति कस्मै एकम् अध्वर्युः एति श्रावयति इति छन्दसां वीर्याय इति ब्रूयात् एतत् वै यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा